हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवः, स्वस्ति नः पूषा विश्ववेदः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिपय ओषधीषु पयोधिरन्तरिक्षे पयोदः पयस्वतिः प्रदिशा सन्तु। वयं महाविष्णोरराटमसि, विष्णोष्णपत्रेस्तो विष्णोस्योरसि, विष्णो ध्रुवोऽसि, विष्णमसि विष्णवे त्वः। अग्निर्देवता, वातो देवता, सूर्यो देवता, चन्द्रमा देवता, वसवो देवता, रुद्रा देवता, आदित्या देवता, मरुतो देवता, विश्वे देवा देवता, बृहस्पतिर्देवतेन्द्रो देवता, वरुणो देवता, द्यौः शान्तिरन्तरिक्षगुं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवः शान्ति ब्रह्मः शान्तिः, सर्वगुं शान्ति शान्ति सामा शान्तिरेधि, शान्तिर्भवतु। ॐ श्री महागणाधिपतयेभ्यो नमः। उमामहेश्वराय नमः। सजीवन्द्राय नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताय नमः। स्थानदेवताय नमः। क्रम प्रधान श्री अमुक देवी देवताभ्यो नमो नमः। हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं यदायुः। शतमिन्न शरदो अन्ति देवः, यत्रा न चक्राधरसन्दनुनामः, पुत्रासो यत्र पितरो भवन्ति। मा नो मद्यारीरिषदा दुर्गन्धो अदितिर्द्यौः अदितिरन्तरिक्षमतिर्माता स पिता स पुत्रः स विश्वे देवः। अदितिः पञ्चजनामृतजानी त्वं पत्नीभिरनुगच्छेम देवः। पुत्रे भ्रातरे विरुतः हिरणं नाकं घृवणानः तुसि लोके तुके पृष्ठे अधिरोचने दिवः आयुषं वचसगुं रायस्पोषमोदिबलमिदगुं महिरणोत्स्वा जैत्राय विशता ब्रह्मद्योः शान्तिरन्तरिक्षगुं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवः शान्तिर्ब्रह्म शान्तिः, सर्वगुं शान्ति शान्ति सामा शान्तिरेधि, शान्तिर्भवतु। बोलिए शंकर भगवान की जय। बोलो समस्त देवी देवताओं की जय। बोलो संकट मोचन वीर हनुमान जय। सीताराम लक्ष्मण महावीर की जय। बोलो गंगा मैया की जय। सत्य सनातन धर्म की जय। धर्म की जय हो। धर्म की जय। अधर्म का नाश हो। प्राणियों में कल्याण हो। विश्व का कल्याण हो। ओम नमः पार्वती पतये, हर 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 महादेव शंभु हर। अच्छा, ये बात जी साहब, दो बातें आपने।